శ్రీనాథే पर्याप्य अनन्तराजा सर्वस्तोमोदिराय समुद्धमहत्वपदस्याब्दे सर्वस्य सिद्धै सर्वमेव तेनाप्नोति सर्वं जयति यशोदायि च गोदायि धनदायि महाधने धनं मे जुषदान् देवी सर्वकामात् सचितरे पुत्रपौत्रधनं धान्यम् अस्ति स्वाजा विमोरथं प्रजानां भवति माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते संसृष्टं धनमुभयं समाकृतमस्मभ्यं धन्तां वर्णस्वमन्युः प्रियं ददाना हृदयेषु शत्रुपहरानिलयितानिवृत्तिरस्तु शत्रुबाध निवारणोऽस्तु मनसिद्धिरस्तु आयुष्याभिवृद्धिरस्तु सिद्धिरस्तु मनोभीष्टप्रसादसिद्धिरस्तु सच्चाः सन्तु यजमानस्य कामाः।